गुरुभ्यो नमः। मित्रों, श्रीमद् भगवद गीता हिंदू धर्म का प्रधान धर्म ग्रंथ है। संस्कृत भाषा यह देव भाषा है, लेकिन कुछ वर्षों में संस्कृत भाषा का जिस दृष्टि से प्रचार प्रसार होना चाहिए था, भारतवर्ष में वो हुआ नहीं, और इसलिए श्रीमद् भगवद गीता संस्कृत में होने के कारण हम लोग सोचते हैं कि क्या हमें गीता पढ़ना आएगा। तो यही विचार मेरे भी मन में आया कि हिंदू धर्म का प्रधान ग्रंथ हम सभी को पढ़ना आना आवश्यक है, और इसलिए मेरा यह प्रयास है कि श्रीमद् भगवद गीता को बड़े सरलता से हम पढ़ सके। इसलिए श्रीमद् भगवद गीता का यह संथा वर्ग आपको आसानी से गीता पढ़ना आएगी, यह मेरा प्रयास है। आप लोग, मैं जैसे जैसे श्लोकों को बोलते जाऊंगा, आप मेरे पीछे दोहराते रहिएगा। प्रभु कृपा और मेरा विश्वास इस प्रकार का है कि आप भी यह अद्भुत ग्रंथ बड़े सरलता से पढ़ पाओगे। श्री गणेशाय नमः। श्री गणेशाय नमः। श्री सरस्वत्यै नमः। श्री सरस्वत्यै नमः। श्री गुरुभ्यो नमः। श्री गुरुभ्यो नमः। ओम श्री परमात्मने नमः। श्री परमात्मने नमः। अथ प्रथमोऽध्यायः। प्रथमोऽध्यायः। धृतराष्ट्र उवाच। धृतराष्ट्र उवाच। धर्मक्षेत्रे कुरुक्षेत्रे। धर्मक्षेत्रे कुरुक्षेत्रे। धर्मक्षेत्रे कुरुक्षेत्रे। धर्मक्षेत्रे कुरुक्षेत्रे। समवेतायुयुत्सवा। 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 मामका पाण्डवाश्चैव। मामका पाण्डवाश्चैव। मामका पाण्डवाश्चैव। मामका पाण्डवाश्चैव। किमकुर्वत सञ्जय। किमकुर्वत सञ्जय। किमकुर्वत सञ्जय। किमकुर्वत सञ्जय। सञ्जय उवाच। सञ्जय उवाच। दृष्ट्वा तु पाण्डवानीकम्। दृष्ट्वा तु पाण्डवानीकम्। दृष्ट्वा तु पाण्डवानीकम्। दृष्ट्वा तु पाण्डवानीकम्। व्यूढं दुर्योधनस्तदा। व्यूढं दुर्योधनस्तदा। व्यूढं दुर्योधनस्तदा। व्यूढं दुर्योधनस्तदा। आचार्यमुपसंगम्य। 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 राजा वचनमब्रवीत्। राजा वचनमब्रवीत्। राजा वचनमब्रवीत्। राजा वचनमब्रवीत्। पश्यैतां पाण्डुपुत्राणाम्। पश्यैतां पाण्डुपुत्राणाम्। पश्यैतां पाण्डुपुत्राणाम्। पश्यैतां पाण्डुपुत्राणाम्। आचार्य महतीं चमूम्। आचार्य महतीं चमूम्। आचार्य महतीं चमूम्। आचार्य महतीं चमूम्। व्यूढां द्रुपदपुत्रेण। व्यूढां द्रुपदपुत्रेण। व्यूढां द्रुपदपुत्रेण। व्यूढां द्रुपदपुत्रेण।
तव शिष्येण धीमता तव शिष्येण धीमता अत्र शूरा महेश्वासा अत्र शूरा महेश्वासा भीमार्जुन समायुधि भीमार्जुन समायुधि युयुधानो विराटश्च युयुधानो विराटश्च द्रुपदश्च महारथ द्रुपदश्च महारथ धृष्टकेतुश्चेकितान् धृष्टकेतुश्चेकितान् काशीराजश्च वीर्यवान् काशीराजश्च वीर्यवान् पुरोजित् कुन्तिभोजश्च पुरोजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवा शैब्यश्च नरपुङ्गवा युधामन्युश्च विक्रान्त युधामन्युश्च विक्रान्त उत्तमौजाश्च वीर्यवान् उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः सर्व एव महारथाः अस्माकं तु विशिष्टाये अस्माकं तु विशिष्टाये तान्निबोध द्विजोत्तम तान्निबोध द्विजोत्तम नायका मम सैन्यस्य नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते संज्ञार्थं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जय कृपश्च समितिञ्जय अश्वत्थामा विकर्णश्च अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च सौमदत्तिस्तथैव च अन्ये च बहवः शूरा अन्ये च बहवः शूरा
मदर्थे त्यक्तजीविताः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणा नानाशस्त्रप्रहरणा सर्वे युद्धविशारदाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकम् अपर्याप्तं तदस्माकम् बलं भीष्माभिरक्षितम् बलं भीष्माभिरक्षितम् पर्याप्तं तिदमेतेषाम् पर्याप्तं त्विदमेतेषाम् बलं भीमाभिरक्षितम् बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु अयनेषु च सर्वेषु यथा भागमवस्थिताः यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षम् तस्य सञ्जनयन् हर्षम् कुरु वृद्धः पितामह कुरु वृद्धः पितामह सिंहनादं विनद्योच्चैः सिंहनादं विनद्योच्चैः शङ्खं दद्मौ प्रतापवान् शङ्खं दद्मौ प्रतापवान् ततः शङ्खाश्च भैर्यश्च ततः शङ्खाश्च भैर्यश्च पणवानकगोमुखाः पणवानकगोमुखाः सहसैवाभ्यहन्यन्त सहसैवाभ्यहन्यन्त सशब्दस्तुमुलोऽभवत् सशब्दस्तुमुलोऽभवत् ततः श्वेतैर्हयैर्युक्ते ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ महति स्यन्दने स्थितौ माधव पाण्डवश्चैव माधव पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतु
दिव्यौ शङ्खौ प्रदध्मतु दिव्यौ शङ्खौ प्रदध्मतु दिव्यौ शङ्खौ प्रदध्मतु पाञ्चजन्यं हृषीकेशो पाञ्चजन्यं ऋषिकेशो पाञ्चजन्यं हृषीकेशो पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जय देवदत्तं धनञ्जय देवदत्तं धनञ्जय देवदत्तं धनञ्जय पौण्ड्रं दध्मौ महाशङ्खम् पौण्ड्रं दद्मौ महाशङ्खम् पौण्ड्रं दध्मौ महाशङ्खम् पौण्ड्रं दद्मौ महाशङ्खम् भीमकर्मावृकोदरा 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 अनन्तविजयं राजा अनन्तविजयं राजा अनन्तविजयं राजा अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिर कुन्तीपुत्रो युधिष्ठिर कुन्तीपुत्रो युधिष्ठिर कुन्तीपुत्रो युधिष्ठिर नकुलः सहदेवश्च नकुलः सहदेवश्च नकुलः सहदेवश्च नकुलः सहदेवश्च सुघोषमणिपुष्पकौ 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 काश्यश्च परमेश्वास काश्यश्च परमेश्वास काश्यश्च परमेश्वास काश्यश्च परमेश्वास शिखण्डी च महारथः शिखण्डी च महारथः शिखण्डी च महारथः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च दृष्टद्युम्नो विराटश्च धृष्टद्युम्नो विराटश्च दृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः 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 द्रुपदो द्रौपदेयाश्च द्रुपदो द्रौपदेयाश्च द्रुपदो द्रौपदेयाश्च द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सर्वशः पृथिवीपते सर्वशः पृथिवीपते सर्वशः पृथिवीपते सौभद्रश्च महाबाहु सौभद्रश्च महाबाहु सौभद्रश्च महाबाहु सौभद्रश्च महाबाहु शङ्खान् दध्मु पृथक् पृथक् शङ्खान् दद्मु पृथक् पृथक् शङ्खान् दध्मु पृथक् पृथक् शङ्खान् दद्मु पृथक् पृथक् सघोषोदार्तराष्ट्राणां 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 हृदयानि व्यदारयत् हृदयानि व्यदारयत् हृदयानि व्यदारयत् हृदयानि व्यदारयत् नभश्च पृथिवीं चैव नभश्च पृथिवीं चैव नभश्च पृथिवीं चैव नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् मुनो व्यनुनादयन् तुमुलो व्यनुनादयन् मुनो व्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा अथ व्यवस्थितान् दृष्ट्वा अथ व्यवस्थितान् दृष्ट्वा अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वज धार्तराष्ट्रान् कपिध्वज धार्तराष्ट्रान् कपिध्वज धार्तराष्ट्रान् कपिध्वज प्रवृत्त
प्रवृत्ते शस्त्रसम्पाते प्रवृत्ते शस्त्रसम्पाते प्रवृत्ते शस्त्रसम्पाते प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डव धनुरुद्यम्य पाण्डव धनुरुद्यम्य पाण्डव धनुरुद्यम्य पाण्डव ऋषिकेशं तदा वाक्य ऋषिकेशं तदा वाक्य ऋषिकेशं तदा वाक्य ऋषिकेशं तदा वाक्य मिदमाह महीपते इदमामहीपते मिदमाह महीपते इदमामहीपते अर्जुन उवाच अर्जुन उवाच सेनयोरुभयोर्मध्ये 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 रथं स्थापयमेच्युत रथं स्थापयमेच्युत रथं स्थापयमेच्युत रथं स्थापयमेच्युत यावदेतान्निरीक्षेऽहम् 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 योद्धुकामानवस्थितान् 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 कैर्मया सह योद्धव्य कैर्मया सह योद्धव्य कैर्मया सह योद्धव्य कैर्मया सह योद्धव्य मस्मिन् रणसमुद्यमे अस्मिन् रणसमुद्यमे मस्मिन् रणसमुद्यमे अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहम् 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 य एतेऽत्र समागताः य एतेऽत्र समागताः य एतेऽत्र समागताः य एतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेर् धार्तराष्ट्रस्य दुर्बुद्धेर् धार्तराष्ट्रस्य दुर्बुद्धेर् धार्तराष्ट्रस्य दुर्बुद्धेर् युद्धे प्रियचिकीर्षव युद्धे प्रियचिकीर्षव युद्धे प्रियचिकीर्षव युद्धे प्रियचिकीर्षव संजय उवाच संजय उवाच एवमुक्तो ऋषिकेशो एवमुक्तो ऋषिकेशो एवमुक्तो ऋषिकेशो एवमुक्तो ऋषिकेशो गुडाकेशेन भारत गुडाकेशेन भारत गुडाकेशेन भारत गुडाकेशेन भारत सेनयोरुभयोर्मध्ये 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 स्थापयित्वा रथोत्तमम् स्थापयित्वा रथोत्तमम् स्थापयित्वा रथोत्तमम् स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखता भीष्मद्रोणप्रमुखता भीष्मद्रोणप्रमुखतः भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् सर्वेषां च महीक्षिताम् सर्वेषां च महीक्षिताम् सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् उवाच पार्थ पश्यैतान् उवाच पार्थ पश्यैतान् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति समवेतान् कुरूनिति समवेतान् कुरूनिति समवेतान् कुरूनिति तत्रापश्य स्थितान् पार्थ तत्रापश्य स्थितान् पार्थ तत्रापश्य स्थितान् पार्थ तत्रापश्य स्थितान् पार्थ पितॄनथ पितामहान् पितॄनथ पितामहान्
पितॄनथ पितामहान् पितॄनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् आचार्यान् मातुलान् भ्रातॄन् आचार्यान् मातुलान् भ्रातॄन् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा पुत्रान् पौत्रान् सखींस्तथा पुत्रान् पौत्रान् सखींस्तथा पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् सुहृदश्चैव अशुरान् सुरदश्चैव श्वशुरान् सुहृदश्चैव अशुरान् सुरदश्चैव सेनयोरुभयोरपि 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 तान् समीक्ष्य स कौन्तेय तान् समीक्षस्य कौन्तेय तान् समीक्ष्य स कौन्तेय तान् समीक्ष्य स कौन्तेय सर्वान् बन्धूनवस्थितान् सर्वान् बन्धूनवस्थितान् सर्वान् बन्धूनवस्थितान् सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टो कृपया परयाविष्टो कृपया परयाविष्टो कृपया परयाविष्टो विषीदन्निदमब्रवीत् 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 अर्जुन उवाच अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण दृष्ट्वेमं स्वजनं कृष्ण दृष्ट्वेमं स्वजनं कृष्ण दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितम् युयुत्सुं समुपस्थितम् युयुत्सुं समुपस्थितम् युयुत्सुं समुपस्थितम् सीदन्ति मम गात्राणि सीदन्ति मम गात्राणि सीदन्ति मम गात्राणि सीदन्ति मम गात्राणि मुखं च परिशुष्यति मुखं च परिशुष्यति मुखं च परिशुष्यति मुखं च परिशुष्यति वेपथुश्च शरीरे मे वेपथुश्च शरीरे मे वेपथुश्च शरीरे मे वेपथुश्च शरीरे मे रोमहर्षश्च जायते रोमहर्षश्च जायते रोमहर्षश्च जायते रोमहर्षश्च जायते गाण्डीवं स्रंसते हस्तात् गाण्डीवं संसते हस्तात् गाण्डीवं स्रंसते हस्तात् गाण्डीवं संसते हस्तात् त्वक्चैव परिदह्यते त्वच्चैव परिदह्यते त्वक्चैव परिदह्यते त्वच्चैव परिदह्यते न च शक्नोम्यवस्थातुं न च शक्नोम्यवस्थातुं न च शक्नोम्यवस्थातुं न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः भ्रमतीव च मे मनः भ्रमतीव च मे मनः भ्रमतीव च मे मनः निमित्तानि च पश्यामि निमित्तानि च पश्यामि निमित्तानि च पश्यामि निमित्तानि च पश्यामि विपरीतानि केशव विपरीतानि केशव विपरीतानि केशव विपरीतानि केशव न च श्रेयोनुपश्यामि न च श्रेयोनुपश्यामि न च श्रेयोनुपश्यामि न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे हत्वा स्वजनमाहवे हत्वा स्वजनमाहवे हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न काङ्क्षे विजयं कृष्ण न काङ्क्षे विजयं कृष्ण न काङ्क्षे विजयं कृष्ण
न च राज्यं सुखानि च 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 किन्नो राज्येन गोविन्द किन्नो राज्येन गोविन्द किन्नो राज्येन गोविन्द किन्नो राज्येन गोविन्द किं भोगैर्जीवितेन वा किं भोगैर्जीवितेन वा किं भोगैर्जीवितेन वा किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितन्नो येषामर्थे काङ्क्षितन्नो येषामर्थे काङ्क्षितन्नो येषामर्थे काङ्क्षितन्नो राज्यं भोगा सुखानि च राज्यं भोगा सुखानि च राज्यं भोगा सुखानि च राज्यं भोगा सुखानि च तैमेव स्थिता युद्धे तैमेव स्थिता युद्धे तैमेव स्थिता युद्धे तैमेव स्थिता युद्धे प्राणान् त्यक्त्वा धनानि च प्राणान् त्यक्त्वा धनानि च प्राणान् त्यक्त्वा धनानि च प्राणान् त्यक्त्वा धनानि च आचार्या पितरः पुत्रास् आचार्या पितरः पुत्रास् आचार्या पितरः पुत्रास् आचार्या पितरः पुत्रास् तथैव च पितामहाः तथैव च पितामहाः तथैव च पितामहाः तथैव च पितामहाः मातुलाश्वशुरा पौत्रा मातुलाश्वशुरा पौत्रा मातुलाश्वशुरा पौत्रा मातुलाश्वशुरा पौत्रा शाला सम्बन्धिनस्तथा शाला सम्बन्धिनस्तदा शाला सम्बन्धिनस्तथा शाला सम्बन्धिनस्तथा एतान्न हन्तुमिच्छामि एतान्न हन्तुमिच्छामि एतान्न हन्तुमिच्छामि एतान्न हन्तुमिच्छामि घ्नतोऽपि मधुसूदन नतोऽपि मधुसूदन घ्नतोऽपि मधुसूदन नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य अपि त्रैलोक्यराज्यस्य अपि त्रैलोक्यराज्यस्य अपि त्रैलोक्यराज्यस्य हेतो किन्नु मही कृते हेतो किन्नु मही कृते हेतो किन्नु मही कृते हेतो किन्नु मही कृते निहत्य धार्तराष्ट्रान्न निहत्य धार्तराष्ट्रान्न निहत्य धार्तराष्ट्रान्न निहत्य धार्तराष्ट्रान्न का प्रीति स्या जनार्दन का प्रीति स्या जनार्दन का प्रीति स्या जनार्दन का प्रीति स्या जनार्दन पापमेवाश्रयेदस्मान् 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 हत्वैतानाततायिना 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 तस्मान्नार्हा वयं हन्तुम् तस्मान्नार्हा वयं हन्तुं तस्मान्नार्हा वयं हन्तुम् तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् धार्तराष्ट्रान् स्वबान्धवान् धार्तराष्ट्रान् स्वबान्धवान् धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा स्वजनं हि कथं हत्वा स्वजनं हि कथं हत्वा स्वजनं हि कथं हत्वा सुखिनः स्याम माधव सुखिनः स्याम माधव
सुखिनः स्याम माधव सुखिनः स्याम माधव यद्यप्येतेन पश्यन्ति यद्यप्येतेन पश्यन्ति यद्यप्येतेन पश्यन्ति यद्यप्येतेन पश्यन्ति लोभोपहत चेतस लोभोपहत चेतस लोभोपहत चेतसः लोभोपहत चेतस कुलक्षयकृतं दोषं कुलक्षयकृतं दोषं कुलक्षयकृतं दोषं कुलक्षयकृतं दोषं मित्रदोहे च पातकम् मित्रदोहे च पातकम् मित्रदोहे च पातकम् मित्रदोहे च पातकम् कथं न ज्ञेयमस्माभिः कथं न ज्ञेयमस्माभिः कथं न ज्ञेयमस्माभिः कथं न ज्ञेयमस्माभिः पापादस्मान्निवर्तितुम् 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 कुलक्षयकृतं दोषं कुलक्षयकृतं दोषं कुलक्षयकृतं दोषं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन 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 कुलक्षये प्रणश्यन्ति कुलक्षये प्रणश्यन्ति कुलक्षये प्रणश्यन्ति कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनाः कुलधर्मा सनातनाः कुलधर्मा सनातनाः कुलधर्मा सनातनाः धर्मे नष्टे कुलं कृष्ण धर्मे नष्टे कुलं कृष्ण धर्मे नष्टे कुलं कृष्ण धर्मे नष्टे कुलं कृष्ण मधर्मोऽभिभवत्युत मधर्मो विभवत्युत मधर्मोऽभिभवत्युत मधर्मो विभवत्युत अधर्माभिभवात् कृष्ण अधर्माभिभवात् कृष्ण अधर्माभिभवात् कृष्ण अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः प्रदुष्यन्ति कुलस्त्रियः प्रदुष्यन्ति कुलस्त्रियः प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय स्त्रीषु दुष्टासु वार्ष्णेय स्त्रीषु दुष्टासु वार्ष्णेय स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्कर जायते वर्णसङ्कर जायते वर्णसङ्कर वर्णसङ्कर सङ्करो नरकायैव शङ्करो नरकायैव सङ्करो नरकायैव शङ्करो नरकायैव कुलघ्नानां कुलस्य च कुलघ्नानां कुलस्य च कुलघ्नानां कुलस्य च कुलघ्नानां कुलस्य च पतन्ति पितरो ह्येषां पतन्ति पितरो ह्येषां पतन्ति पितरो ह्येषां पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः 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 दोषैरेतैकुलघ्नानां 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 वर्णसङ्करकारकै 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 उत्साद्यन्ते जातिधर्मा उत्साद्यन्ते जातिधर्मा उत्साद्यन्ते जातिधर्मा उत्साद्यन्ते जातिधर्मा कुलधर्माश्च शाश्वताः कुलधर्माश्च शाश्वताः
कुलधर्माश्च शाश्वताः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणाम् उत्सन्नकुलधर्माणाम् मनुष्याणां जनार्दन मनुष्याणां जनार्दन नरके नियतं वासो नरके नियतं वासो भवतीत्यनुशुश्रुमा भवतीत्यनुशुश्रुमा अहो बत महत्पापम् अहो बत महत्पापम् कर्तुं व्यवसिता वयम् कर्तुं व्यवसिता वयम् यद्राज्यसुखलोभेन यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः हन्तुं स्वजनमुद्यताः यदि माम प्रतीकार यदि माम प्रतीकार मशस्त्रं शस्त्रपाणय मशस्त्रं शस्त्रपाणय धार्तराष्ट्रारणे हन्युस् धार्तराष्ट्रारणे हन्युस् तन्मे क्षेमतरं भवेत् तन्मे क्षेमतरं भवेत् संजय उवाच एवमुक्त्वार्जुनः सङ्ख्ये एवमुक्तार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् रथोपस्थ उपाविशत् विसृज्य सशरं चापं विसृज्य सशरं चापं शोकसंविघ्नमानस शोकसंविघ्नमानस ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अर्जुन विषाद योगो नाम प्रथमोऽध्यायः। श्रीकृष्णार्पणमस्तु।